हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 40तमं दिनम्। अत्र अग्रिमं प्रकरणं पश्यामः। तद् अनुनासिकसन्धिं पश्यामः। तत्र एकमेव सूत्रं यरो अनुनासिके अनुनासिको वा इति एकमेव सूत्रं। तत्र अनुनासिकविधानं भवति। एकम् उदाहरणं दृष्ट्वा अवगन्तुं शक्नुमः। अत्र प्रथमं सूत्रार्थः। तत्र पदत्रयं वर्तते। यरः, अनुनासिके, अनुनासिकः। अत्र सरलतया अवगन्तुं शक्नुमः। अत्र यरः इति षष्ठी एकवचनान्तरूपम्। अतः यर् वर्णस्य स्थाने अनुनासिका प्रथमा एकवचनान्तम्। अत्र अनुनासिकः भवति कदा अनुनासिके अनुनासिकवर्णे परे इत्युक्ते अनुनासिकवर्णात् पूर्वं यदा यर् वर्णः भवति तदानीं यर् वर्णस्य अनुनासिकवर्णादेशः भवति इति अवगम्यते। अत्र पुनः न पदान्तात् तोरणाम् इत्यस्मात् तत्र पदान्तात् इति अनुवर्तते। अन्यत् सर्वं पूर्वतनवत् एव भवति। अतः यत्र यत्र यर्वर्णः पदान्ते अनुनासिकावर्णात् पूर्वं भवति तत्र सर्वत्र यर्वर्णस्य अनुनासिकादेशः भवति इति सूत्रार्थः। यर् वर्णः कः? अत्र षकारात् क्षम्यताम्, न लिखितं वा? अस्तु, यर्वर्णः नाम तत्र हकारं विहाय सर्वाणि व्यञ्जनानि भवन्ति। अत्र ह यव रट् यकारात् आरभ्य सशसर् हल् तावत्पर्यन्तं सशसर् तावत्पर्यन्तं भवति, हल् न भवति। अतः उभयत्र आरम्भे हकारः, अन्ते हकारः। तत्र हकारद्वयं विहाय मध्ये विद्यमानानि सर्वाणि व्यञ्जनानि तत्र गृह्यन्ते। तत्र यर् इति प्रत्याहारणे अत्र टङ्कनदोषः। अत्र षकारात् परम् इति नास्ति, तत्र हकारं विहाय अन्यानि व्यञ्जनानि इति लेखनीयम्। अनन्तरम् अनुनासिकवर्णे परे इति अवगम्यते। पुनः अनुनासिकः वर्णः आदेशः भवति इति अवगम्यते। अत्र अनुनासिकवर्णाः के के सन्ति इति पृच्छामश्चेत् तत्र वर्गीयव्यञ्जनेषु पञ्चमः वर्गः यः अस्ति तस्मिन् वर्गे यानि व्यञ्जनानि सन्ति तानि अनुनासिकव्यञ्जनानि, अनुनासिकवर्णाः भवन्ति। तत्र क ख ग घ ङ तत्र ङकारः अनुनासिकः, तथा ञकारः चवर्गीयः ञकारः, पुनः टवर्गीयः णकारः, तवर्गीयः नकारः, पवर्गीयः मकारः। एते वर्गीयवर्णाः अनुनासिकाः भवन्ति। तथा अन्यत्र क्वचित् अन्तस्थानामपि अनुनासिकत्वं वर्तते, भवन्तः जानन्ति। तत्र यकारस्य, वकारस्य, लकारस्य च अनुनासिकभेदः दृश्यते। अतः यकारः इति वदामः चेत् यकारद्वयं भवति। अनुनासिकः यकारः, निरनुनासिकः यकारः, तथा वकारस्य तथा लकारस्यपि भवति। परन्तु अत्र पश्यामः चेत् यरो अनुनासिके अनुनासिको वा इत्यत्र पदान्तात् इति अनुवर्तनम् इत्यस्य अनुवृत्तिः भवति। तेन पदस्य अन्ते यर्वर्णः ततः परम् अनुनासिकवर्णः। इत्युक्ते कुत्रचित् पदस्य आदौ अनुनासिकवर्णः भवति चेत् तत्र अयं नियमः इति अर्थः। अतः यकारस्य, वकारस्य, लकारस्य अनुनासिकवर्णाः ये सन्ति ते वर्णाः प्रायशः पदस्य आदौ न दृश्यन्ते इति कारणेन तादृशानि उदाहरणानि न दृश्यन्ते। अतः अत्र उदाहरणानि तु वर्गीयव्यञ्जनानाम् अनुनासिकवर्णानामेव उदाहरणानि अत्र गृह्यन्ते। अत्र इदानीं तत्र यरो अनुनासिके अनुनासिको वा, तत्र वा इत्यपि अस्ति, मया तत्र न लिखितं। तत्र वा इत्येतत् अव्ययं भवति। तत्र विकल्पेन अयं नियमः प्रवर्तते इति ज्ञेयम्। तत्र वा इति लेखनीयमासीत्। अतः सर्वदा इति नास्ति, विकल्पेन एव अयं नियमः प्रवर्तते। यत्र एतादृशं भवति तत्र अनुनासिकादेशः भवति इति ज्ञेयम्। अनन्तरम् इदानीं साक्षात् उदाहरणानि वयं पश्यामः। तत्र एतद् मुरारी इत्यत्र
पुनः एतत् इति पदं पदान्तजष्टुं भवति, दकारस्य दकारादेशः एव भवति, पुनः एतद् मुरारि, ततः परं तत्र ष्टुत्वं वा ष्टुत्वं वा न भवति, ततः परम् अनुनासिकसन्धिः भवति। तत्र दकारः यर्वर्णः हकारं विहाय किञ्चन अन्यद्व्यञ्जनम्, अतः दकारः यर्वर्णः, पुनः ततः परं मकारः अनुनासिकः वर्तते, अतः दकारस्य नकारादेशः तवर्ग्यस्य पञ्चमवर्णः नकारः तत्र आदेशः भवति, अतः एतन् मुरारि इति रूपम्। अतः अत्र अनुनासिकसन्धिः विकल्पेन भवति, यरो अनुनासिके अनुनासिको वा अत्र वा अस्ति, अतः विकल्पेन भवति, अतः रूपद्वयम् एतन् मुरारि एतद् मुरारि एवं रूपद्वयं भवति। तथा अग्रे एकम् उदाहरणं, जगत् माता इत्यत्र पुनः पदान्तजष्टुत्वं भवति, अत्र जगतः माता इति अर्थः विग्रहे कृते। तत्र जगत् माता इति तकारस्य दकारः पदान्तजष्टुत्वं भवति, ततः परम् अनुनासिकसन्धिः विकल्पेन भवति, अतः दकारस्य नकारादेशः विकल्पेन भवति, अतः तत्र जगन्माता इति अनुनासिकादेशे कृते जगन्माता इति रूपम्, अकृते च तत्र जगन्माता इति रूपम्। अनन्तरं अत्र प्रायशः अस्माभिः जगन्माता इत्येव श्रुतं स्यात्, परन्तु तत्र जगन्माता इत्यपि रूपम् अस्ति इति ज्ञेयम्। अनन्तरं वाक् मुखम्, अत्रापि वाक् इत्यस्य पदान्तजष्टुवे कृते तत्र वाग् मुखम् इति भवति, पुनः तत्र अनुनासिकादेशे वाङ् प्लस् मुखं, तत्र पुनः वाङ् मुखम् अथवा वाग् मुखम् एवं रूपद्वयं भवति। अत्र अग्रे पुनः षष् मुख, अत्रापि पदान्तजष्टुवे कृते डकारादेशः भवति, षड् मुख, तस्मात् परं तत्र षण्मुख इति नकारादेशः अनुनासिकादेशः तत्र भवति, अतः तत्रापि रूपद्वयं षण्मुखः षड्मुखः इति। अत्र यद्यपि तत्र षण्मुखः इत्येव श्रूयते भाषायां, तत्र शास्त्रदृष्ट्या षड्मुख एतद्रूपमपि साधु भवति। अस्तु, इदानीम् अत्र अनुनासिकविधाने तत्र एकं वार्तिकमपि दृश्यते, तदेकवारं पठामः। अत्र प्रत्यये भाषायां नित्यम् इति उच्यते। अत्र यरोनुनासिके अनुनासिको वा एतत्तु वैकल्पिकं सूत्रं, परन्तु भाषायां लोकप्रयोगेषु प्रत्यये परे इत्युक्ते यत्र प्रत्यययोजनं भवति तत्र अवश्यं तत्र अनुनासिकादेशः भवति इति अर्थः। अत्र एकं ज्ञातव्यम्, अत्रापि पदान्तात् इति अनुवर्तते। अत्र पदान्तात् इति अनुवर्तते इत्युक्ते पदं किमपि भवति, तस्मात् परं कश्चन प्रत्ययः भवति, तदपि सः प्रत्ययः अनुनासिकादिः भवेत्, तन्नाम पदान्ते यर्वर्णः, तस्मात् परं कश्चन प्रत्ययः, पुनः प्रत्ययस्य आदिमः वर्णः अनुनासिकवर्णः भवेत्, तदानीं तत्र अनुनासिकादेशः नित्यं भवति इति अर्थः। इदानीं पश्यामः चेत् यत्र कुत्रापि वयं प्रत्ययम् इति स्वीकुर्मः चेत् तत्र सर्वत्रापि पदान्ते प्रत्ययः नैव दृश्यते। उदाहरणं रामः इति स्वीकुर्मः चेत् तत्र सुप्रत्ययः, तत्र राम इति प्रातिपदिकात् परमेव सुप्रत्ययः भवति, अतः तत्र राम इत्यस्य पदत्वं न भवति। सुप्रत्यययोजनात् परम् अथवा तिङ् प्रत्यययोजनात् परमेव पदत्वं भवति, अतः तथा एव वयं पठितवन्तः सुप्तिङन्तं पदम् इति। परन्तु
तथा अन्यत्र इदानीं पठति इत्यत्रापि पठ् इति धातुः तत्र ति इति प्रत्ययः अत्रापि पठ अथवा पठ् इत्यस्य पदत्वं नास्ति। अतः सर्वदा शास्त्रे सर्वत्र सामान्यतया किं द्रष्टुं शक्नुमः, प्रत्ययः सर्वदा पदे न भवति, प्रत्यययोजनात् परमेव तत्र पदत्वं सिद्ध्येत इति वयं जानीमः। इदानीं क्वचित् किं भवति, अन्यत्र केचन प्रत्ययाः सन्ति तत्र पदत्वं भवति, प्रत्यययोजनात् पूर्वमेव तस्य पदत्वं भवति। एकम् उदाहरणं वयं दृष्टवन्तः, सर्पिष्टमम् इत्यत्र तमप्रत्ययः तत्र सर्पिस् इति प्रातिपदिकं, परन्तु यद्यपि तत् प्रातिपदिकं भवति परन्तु तत्र प्रत्यययोजनात् पूर्वं यद् अङ्गं भवति तद् अङ्गं तु पदत्वेन ज्ञायते। अतः एव तत्र जष्टुनिषेधः किमर्थम् अति वयं दृष्टवन्तः, पदान्ते जष्टुं किमर्थं न भवति, एषा चर्चा तत्र आगता, किमर्थं तत्र पदत्वम् अस्ति। पुनः तत्र न पदान्त अट्ठोरणाम् इत्यत्र टोः इत्यनेन तत्र शकारस्य निषेधः न भवति इति कारणेन तत्र टकारः भवति। तत् कुत्र भवति, पदान्तात् इति अस्ति इति कारणेन तत्र पदान्ते अत्र सर्पिस् इत्यस्य पदत्वं सिद्ध्यति। अतः किं ज्ञायते, अत्र केषाञ्चन प्रत्ययानां योजने केषाञ्चन प्रत्ययानां योजनात् पूर्वं यदङ्गं भवति तत्र क्वचित् पदत्वं भवति इति ज्ञेयम्। इदानीम् एतादृशपदत्वं कुत्र भवति इति चेत् प्रायशः तद्धितप्रत्ययेषु एव एतादृशपदत्वं दृश्यते। यत्र यत्र तद्धितप्रत्ययानां योजनं भवति, तमप् तरप् इत्येतादृशप्रत्ययाः तत्र सर्वत्र प्रायशः पूर्वतन अङ्गस्य पदत्वं भवति। अतः एव सर्पिस् प्लस् तमं तत्र तमप्रत्ययः तत्र सर्पिस् इत्यस्य अङ्गस्य पदत्वं प्राप्तं। तथा पश्यामः चेत् इदानीं तद्धितप्रत्ययेषु शताधिकप्रत्ययाः सन्ति, तत्र तद्धितप्रत्ययेषु के प्रत्ययाः अनुनासिकादीः आदयः भवन्ति, इत्युक्ते येषां प्रत्ययानाम् आदौ अनुनासिकवर्णाः सन्ति। तथा वयं पश्यामः चेत् तत्र प्रत्ययद्वयमेव अस्ति, मयट् तथा मात्रच् इति। तत्र मयट् इति कश्चन प्रत्ययः तद्धितप्रत्ययः, तथा मात्रच् इत्यपि कश्चन तद्धितप्रत्ययः। अत्र इमौ द्वौ प्रत्ययौ पश्यामः चेत् तत्र यत्र इमौ द्वौ प्रत्ययौ भवतः तस्मात् पूर्वं विद्यमानस्य अङ्गस्य पदसंज्ञा भवति। अतः यरो अनुनासिके अनुनासिकः इत्यस्य प्रसक्तिः तत्र भवितुमर्हति। तथा अनयोः उभयोः अपि प्रत्यययोः तत्र आदौ मकारः अनुनासिकवर्णः अस्ति। अतः तत्र अस्य वार्तिकस्य प्रसक्तिः भवति, अन्यत्र कुत्रापि न दृश्यते। अतः इदानीं कानिचन उदाहरणानि वयं पश्यामः मयट् तथा मात्रच् इत्यस्य। यरोनुनासिके अनुनासिको इत्यस्य उदाहरणानि तत्र तत् प्लस् मात्र इत्यत्र पुनः पदान्तजष्टुवं भवति, तत् मात्र पुनः अनुनासिकादेशः भवति, तेन तकारस्य नकारादेशः, अतः तन्मात्र, अतः तन्मात्र इति रूपं, तन्मात्रम् इति रूपम्। इत्युक्ते तावत् परिमाणम् अस्य अस्ति इत्यस्मिन् अर्थे तत्र तन्मात्रम् इति भवति। परन्तु तत्र वयं न प्रविशामः कुत्र मात्रच् प्रत्ययः कुत्र मयट् प्रत्ययः भवति इति वयं न पश्यामः। परन्तु तत्र मात्रप्रत्ययस्य उदाहरणं तन्मात्रम् इति उदाहरणम्। अग्रे एकम् उदाहरणं वाक् मय इत्यत्र पुनः पदान्तजष्टुवं भवति। अतः वाग्मय इति स्थितिः, तस्मात् परं पुनः गकारस्य नकारादेशः, अतः वाङ्मय इति रूपम्। अत्र रूपद्वयं न भवति, अत्र वैकल्पिकं कार्यं नास्ति। अतः तन्मात्रं वाङ्मयम् इति एकमेव रूपं भवति। अत्रापि तदेव प्रत्ययोजने विकल्पेन कार्यं न भवति इति ज्ञेयम्। अनन्तरम् अग्रे त्वक् मय
इत्यत्र त्वग् मय पुनः त्वङ् मय, अतः त्वङ्मय इति एकमेव रूपम्। अनन्तरं चित् मय, पुनः पदान्तजष्टुं चिद् मय, पुनः अनुनासिकादेशः चिन्मय, अतः चिन्मय इति एकमेव रूपं तत्रापि। इतोपि कानिचन उदाहरणानि पश्यामः। अत्र मृद् मय, अत्र मृद् पुनः पदान्तजष्टुं भवति मृद् मय, ततः परं दकारस्य नकारादेशः अनुनासिकसन्धौ, अतः मृन्मय, अतः मृन्मय इति रूपम्। अत्र विशेषः कः इति चेत् यत्र यत्र अनुनासिकादेशः भवति तत्र क्वचित् नकारः भवितुम् अर्हति। एतादृशम् अत्र तन्मात्र इतिवत् तत्र चिन्मय इतिवत् तत्र कस्यचित् अन्यस्य वर्णस्य नकारादेशः भवति। यत्र यत्र प्रत्यये वा कुत्रचित् अन्यत्र वा यत्र नकारः भवति तत्र किञ्चित् अस्माभिः द्रष्टव्यं, तत्र णत्वं भवितुम् अर्हति वा इति द्रष्टव्यं। तथा पश्यामश्चेत् तत्र मृण्मय इत्यत्र रसाभ्यां नोनः समानपदे इत्यनेन तत्र ऋकारात् परं विद्यमानस्य नकारस्य अपि णत्वं भवितुम् अर्हति। परन्तु तत्र रसाभ्यां नोनः समानपदे इत्येतत् सूत्रं तु श्चुत्वात् पूर्वं भवति। अतः णत्वविधायकानि सूत्राणि 39 सूत्राणि सन्ति, तानि सर्वाणि अपि श्चुत्वात् पूर्वमेव भवन्ति। अतः एकवारम् अत्र अनुनासिकसन्धौ नकारः भवति चेत् ततः परं तस्य णत्वं नैव भवति, अतः मृण्मय इत्येव रूपं भवति। परन्तु क्वचित् कोशेषु तत्र मृण्मयः इति नकारयुक्तं दृश्यते, परन्तु शास्त्रदृष्ट्या तद् साधुः न भवति, परन्तु रूढिरूपत्वेन एव तद् स्वीकरणीयम्। अस्तु, इदानीम् अग्रे अप् मय इत्यत्रापि अब् मय इति चष्ट्व पदान्तचष्ट्वं भवति। पुनः पकारस्य मकारादेशः, तेन अम् मय, तत्र पुनः अम्मय इति रूपम्, इत्युक्ते जलमयम् इति अर्थः। पुनः षष् नाम् इत्यत्र षड् नाम् पुनः षड् नाम्, अत्र कथं पदान्ते जष्टुं भवति षकारस्य डकारः, पुनः नकारस्य नकारः तत्र ष्टुत्वं भवति। कथं भवति? तत्र ष्टुना ष्टुः इत्यनेन विधीयमानस्य ष्टुत्वस्य नापदान्ताद्धोरणाम् इत्यनेन निषेधे कृते सति पुनः तत्र अनां नवति नगरीनाम् इति वाच्यम् इत्यनेन वार्तिकेन पुनः ष्टुत्वनिषेधस्य निषेधे कृते तत्र पुनः ष्टुत्वं भवति, तेन नकारः। अतः षड् नाम् इति स्थितिः। पुनः तत्र पुनः अनुनासिकसन्धिः भवति, डकारस्य नकारादेशः। अत्रापि पुनः अत्र प्रत्यये भाषायां नित्यम् इत्यनेन अत्र नाम् इति प्रत्ययः, अतः तत्रापि अनुनासिकसन्धिः नित्यं भवति, तेन षण्णाम् इति एकमेव रूपम्। परन्तु यत्र षण्णवतिः अत्र षण्नगरी वयं दृष्टवन्तः, तत्र नवतिनगरी एतद् प्रत्ययः नास्ति, अतः तत्र विकल्पेन रूपद्वयं भवति, अतः षण्णाम् इत्यत्र एकमेव रूपम्। तथा अग्रिमम् उदाहरणमेकं वच् मि इत्यत्र चकारस्य तत्र किमपि कार्यं न भवति। अत्र वस्तुतः वयं चिन्तयामः मकारः अनुनासिकवर्णः, तस्मात् पूर्वं तत्र यर्वर्णः अस्ति तत्र अनुनासिकः भवेत् इति वयं चिन्तयामः, परन्तु तत्र वच् इत्यत्र पदत्वं नास्ति। अत्र मि इति तिङ् प्रत्ययः, तिङ् प्रत्ययात् परमेव तत्र पदत्वं भवति,
तेन तत्र वच्मि इत्येव रूपं तत्र सन्धिकार्याणि नैव दृश्यन्ते। अस्तु, एतावता तत्र यरो अनुनासिके अनुनासिको वा इत्यस्य अध्ययनं समाप्यते। अत्र प्रश्नाः सन्ति वा? एनी क्वेश्चन्स् सो फार्? नमस्कारः महोदय। नमस्कारः। अत्र मृण्मया अत्र नत्वं न भवति इति उक्तवान् किल? दशाभ्याम्। आम्। पुनः एकवारं विवरणं करोतु। तदेव अत्र नकारः कथं भवति? यरो अनुनासिके अनुनासिको वा इत्यनेन भवति, परन्तु नत्वविधायकं सूत्रं तु एतस्मात् पूर्वं विद्यते। स्तोः श्चुनाश्चुः इत्यस्मात् पूर्वं विद्यते। महोदय? आम्, स्तोः श्चुनाश्चुः इत्यस्मात् सूत्रात् पूर्वं नत्वविधायकं सूत्रं विद्यते। तत्रैव नकारस्य नकारः भवति, परन्तु यदि अत्र यरो अनुनासिक अनुनासिको वा भवति तस्मात् परं पूर्वतनसूत्रस्य प्रसक्तिः न भवति। अत्र पूर्वतरा सिद्धम् इत्यनेन निषेधः भवति। अतः मृण्मया एव वक्तव्यं, मृण्मया न। आम् आम्। धन्यवादः। अस्तु अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।